श्री लक्ष्मी गायत्री मंत्रस्तुतिः। श्रीर्लक्ष्मी कल्याणी कमला कमलालया पद्मा मामकचेतसत्मनि हृत्पद्मे वसतु विष्णुना साकं तत्सदोश्रीमिति पदै चतुर्भिश्चतुरागमैः चतुर्मुखस्तुता मह्यम् इन्दिरेट्टं प्रयच्छतु। सच्चित्सुखत्रयी मूर्ति सर्वपुण्यफलात्मिका सर्वेशमयि मह्यम् इन्दिरेट्टं प्रयच्छतु। विद्या वेदान्त सिद्धान्त विवेचन विचारजा विष्णुस्वरूपिणी मह्यम् इन्दिरेट्टं प्रयच्छतु। तुनीयाद्वैत विज्ञान सिद्धिसत्ता स्वरूपिणी सर्वतत्त्वमयी मह्यम् इन्दिरेट्टं प्रयच्छतु। वरदाभयदाम्बोज धरपाणिचतुष्टया वागीसजननी मह्यम् इन्दिरेट्टं प्रयच्छतु। वेचकैः पूरकैः पूर्ण कुम्भकैः पूतदेगिभिः मुनिभिर्भाविता मह्यम् इन्दिरेट्टं प्रयच्छतु। नीत्यक्षरमुपासन्तो यत्प्रसादेन सन्ततिं कुलस्य प्राप्नुयुर्मह्यम् इन्दिरेट्टं प्रयच्छतु। यन्त्रमन्त्रक्रियासिद्धि रूपा सर्वसुखात्मिका यजनादिमयी मह्यम् इन्दिरेट्टं प्रयच्छतु। भगवत्यच्युते विष्णौ अनन्ते नित्यवासिनी भगवत्यमला मह्यम् इन्दिरेट्टं प्रयच्छतु। गोविप्रवेदसूर्याग्नि गङ्गाबिल्वसुवर्णगा सालग्राममयी मह्यम् इन्दिरेट्टं प्रयच्छतु। देवता देवतानां च क्षीरसागरसम्भवा कल्याणी भार्गवी मह्यम् इन्दिरेट्टं प्रयच्छतु। भक्तियो वचसा नित्यं सत्यमेव न चानृतो तस्मिन् या रमते मह्यम् इन्दिरेट्टं प्रयच्छतु। स्यमन्तकादिमणयो यत्प्रसादांशकांशकाः अनन्तविभवा मह्यम् इन्दिरेट्टं प्रयच्छतु। धीराणां व्यासवाल्मीकि पूर्वाणां वाचकं तपः यत्प्राप्तिफलकं मह्यम् इन्दिरेट्टं प्रयच्छतु। मगानुभावैर्मुनिभिः महाभागैस्तपस्विभिः आराध्य प्रार्थिता मह्यम् इन्दिरेट्टं प्रयच्छतु। हिमाचलसुता वाणी सख्यसौभाग्यलक्षणा या मूलप्रकृतिर्मह्यम् इन्दिरेट्टं प्रयच्छतु। धिया भक्त्या भिया वाचा तपःशौचक्रियार्जवैः सद्भिः समर्चिता मह्यम् इन्दिरेट्टं प्रयच्छतु। योगेन कर्मणा भक्त्या श्रद्धया श्रीः समाप्यते सत्यशौचपरैर्मह्यम् इन्दिरेट्टं प्रयच्छतु। योगक्षेमौ सुखादीनां पुण्यजानां निजार्तिने ददाति तयया मह्यम् इन्दिरेट्टं प्रयच्छतु। न शरीराणि चेतांसि करणानि सुखानि च यदधीनानि सा मह्यम् इन्दिरेट्टं प्रयच्छतु। प्रज्ञामायुर्बलं वित्तं प्रजामारोग्यमीशतां यशः पुण्यं सुखं मह्यम् इन्दिरेट्टं प्रयच्छतु। चोरारिव्याळरोगार्ण प्रगपीडा निवारिणी अनीतिरभयं मह्यम् इन्दिरेट्टं प्रयच्छतु। दयामाश्रितवात्सल्यं दाक्षिण्यं सत्यशीलता नित्यं यावगते मह्यम् इन्दिरेट्टं प्रयच्छतु। या देव्यव्याजकरुणा या जगञ्जननी रमा स्वतन्त्रशक्तिर्या मह्यम् इन्दिरेष्टं प्रयच्छतु ब्रह्मण्यः सुब्रह्मण्योक्ता
गायत्यक्षरसंहिता इष्टसिद्धिर्भवेन्नित्यं पठतामिन्दिरास्तुतिम् इति श्रीलक्ष्मी गायत्री मन्त्रस्तुतिः सम्पूर्णम्।